एषः रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रस्तुत्री रत्नावली शर्मा। राष्ट्रपतिना रामचन्द्र पौडेलेन सर्वोच्च न्यायालये षड् न्यायाधीशाः नियुक्ताः सन्ति। नेपालस्य संविधानस्य अनुसारेण राष्ट्रपतिना पौडेलेन न्याय परिषदः परामर्शेन षड् न्यायाधीशाः नियुक्ताः वर्तन्ते। सर्वोच्च न्यायालये नियुक्तेषु न्यायाधीशेषु सारंगा सुवेदी, अब्दुल अजीज मुसलमान, महेश शर्मा पौडेलः, टेक प्रसाद ढुंगाना, सुनिल पोखरेलः, बालकृष्ण ढकालश्च सन्ति। तत्पूर्वं संसदीय श्रवण समित्या सर्वोच्च न्यायालयस्य न्यायाधीशानां नियुक्तये परामृष्टानां षण्णां जनानां नामानि सर्वसम्मत्या अनुमोदितानि आसन्। सर्वकारेण ऐषम वर्षस्य कृते इक्षोः न्यूनतम मूल्यं प्रति क्विण्टलमितं 35,600 रूप्यकाणि निर्धारितानि सन्ति। सिंहप्रासादे पूर्वेद्युः उपविष्टेन मन्त्रिपरिषदः उपवेशेन उद्योगेन दातव्यानि 65,500 सर्वकारीयानुदानं 70 रूप्यकाणि आहत्य 35,600 रूप्यकाणि निर्धारितानीति संचार सूचना प्रविधि मन्त्री रेखा शर्मा अज्ञापयत्। मन्त्रिपरिषदः उपवेशस्य नवीन कार्यकक्षम् उद्घाटयितुं गतदिवसीयोपवेशः आकारितः, यस्मिन् सर्वकारस्य वर्षावधिक समीक्षया सह विमर्शनं च विहितमिति मन्त्री शर्मा अवदत्। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः स्वस्य वर्षावधिक कार्यकालं गभीरेण समीक्ष्य आत्मना आगामिनी कार्ययोजना निर्मास्यते इति वदति। कृषि पशुपक्षी विकास भूमि व्यवस्था सहकारी विपन्नता निवारण मन्त्रालययोः संयुक्त वार्षिक समीक्षोपवेशे ह्यः प्रधानमन्त्री प्रचण्डः अबोजत्। जनतां केन्द्रे निधाय सर्वकारीय निकायैः कार्याणि विधातव्यानि। द्वयोरेव मन्त्रालययोः समग्र स्थितिं जानन् प्रधानमन्त्री प्रचण्ड अकथयत्। अतः परं नियमित रूपेण विमर्शन समीक्षा मूल्याङ्कनानि प्रारप्स्यन्ते। देशस्य अर्थतन्त्रस्य राजनीतेः समाजस्य च मुख्यं संयन्त्रं कृषिः भूमिश्च स्तः इति वास्तविकतां प्रस्तुवन् प्रधानमन्त्री प्रचण्डः कृषौ विकासस्य मूलाधाररूपायां न निर्मितायां भूमेः वैज्ञानिक व्यवस्थापने च न विहिते समृद्धि अधिगन्तुं न शक्यते इति प्रत्यपादयत्। रासायनिक मलाय सदैव वैदेशिकोत्पादकेषु एव विश्वासो धर्तुं न शक्यते इति चर्चयन् प्रधानमन्त्री प्रचण्ड अभाषत। अतः परं स्वदेशे एव मलोत्पादनशालायाः स्थापनार्थं चिन्तनीयम्। आगामिनः आर्थिक वर्षस्य नीति कार्यक्रमाणाम् आय व्यय विवरणस्य च विगतकालस्य अपेक्षया भिन्न रूपेण निर्माणस्य आवश्यकतां दर्शयन् प्रधानमन्त्री प्रचण्डः अवदत्। एतदर्थं शीघ्रं सम्बद्ध पक्षैः विमृक्ष्यते। उपवेशे कृषि पशुपक्षी विकास मन्त्री डाक्टर बेदुराम भूषाल अवोचत्। आपण व्यवस्थापने कृषौ आधारितस्य उद्योगस्य विकासे प्राविधिक जनशक्तेः उत्पादने च बलं प्रदाय कृषि क्षेत्रस्य उत्पादकत्वं वर्धितव्यम्। भूमि व्यवस्था सहकारी विपन्नता निवारण मन्त्री रञ्जिता श्रेष्ठ चौधरी गृहभूमिहीनानां अव्यवस्थित रूपेण निवसतां जनानां हलधर पशुचारकाणां च समस्यानां सम्बोधनाय सर्वकारेण गभीरतया अग्रेसरता अवलम्बितास्तीति असूचयत्। नेपाली कांग्रेस दलस्य सभापतिः शेरबहादुर देउवा भाषते नेपालस्य पत्रकारिता सुधारस्य मार्गे वर्तते। नेपाल पत्रकार महासंघस्य कास्की शाखया सञ्चालिते कृति स्मृति वृत्ति सम्मान कार्यक्रमे ह्यः सभापति देउवा पत्रकारितायाः माध्यमेन पत्रकारैः रचनात्मकालोचना करणीया इत्यत्र बलं प्रादात्। पूर्व सांसदस्य उद्योगपतेः स्वर्गीयस्य सूर्यबहादुर केसी इत्यस्य परिवारेण स्थापितस्य कृति स्मृति पत्रकारिता वृत्ति सम्मानः पत्रकारत्रयाय प्रदत्तो वर्तते। प्रधान सेनापतिः प्रभुराम शर्मा निगदति काष्ठमण्डप तराई मधेश द्रुतमार्ग निर्माणाय प्रचलिताः नियमाः बाधकाः सन्ति। प्रतिनिधि सभायाः राज्य व्यवस्था सुशासन समित्याः ह्यः उपवेशे प्रधान सेनापतिः शर्मा पूरा वातावरण संरक्षणाय निर्मितैः कठोरै नियमैः सम्प्रति विकास निर्माण कार्याणि अवरुद्धानि सन्तीति चर्चयन् द्रुतमार्ग निर्माणाय वनाधिनियमे विद्यमानेन वृक्षच्छेद सम्बद्धेन प्रावधानेन सहैव भूप्राप्ति विधेरपि संशोधनम् आवश्यकमस्तीति अवोचत्। प्रधान सेनापति शर्मा विधि नियम परिधौ नेपाली सेना पारदर्शी रूपेण कार्यं विदधानास्ति। विधि नियमानां संशोधनाभावे न केवलं द्रुतमार्ग प्रत्युत नेपालस्य कापि परियोजना सहजतया पूर्णतां न भवतीति इत्यगदत्।
विमर्शने सांसदैः द्रुतमार्ग निर्माण सम्बद्धेषु सर्वेष्वपि पक्षेषु समन्वयं कृत्वा शीघ्रतया कार्य सम्पादनाय अग्रे वर्धनीयम् इति कथितम्। अत्रान्तरे प्रतिनिधि सभायाः राज्य व्यवस्था सुशासन समित्या प्रधानमन्त्रिणा उपप्रधानमन्त्रिणा रक्षा मन्त्रिणा मुख्य सचिवेन च सह परामर्शं विधाय कार्यम् अग्रे नेतुं परामृष्टमस्ति। संचार सूचना प्रविधि मन्त्री रेखा शर्मा गदति स्वदेशे एव सुरक्षण मुद्रण सम्बद्धं गुणस्तरीयं कार्यं कर्तुं विशिष्टीकृत निकायस्य स्थापना विधीयते। प्रतिनिधि सभायाः शिक्षा स्वास्थ्य सूचना प्रविधि समित्याः ह्य उपवेशे संचार मन्त्री शर्मा विचाराधीनस्य सुरक्षण मुद्रण सम्बद्धस्य विधेयकं राष्ट्रिय गौरवयुक्ता योजना रूपेण अग्रे सारयितुं सर्वकारः प्रतिबद्धोऽस्तीति समस्पष्टयत्। मन्त्रालयस्य सचिवः कृष्णबहादुर राउत अवोचत् सांसदेभ्यः प्राप्तं परामर्शम् आधृत्य विधेयकं समृद्धं विधास्यते। नगरीय विकास मन्त्री सीता गुरुङ कथयति स्रोतसां सुनिश्चयनस्य अभावेन कतिपय महत्वपूर्णानां योजनानां निर्माण कार्यं प्रारब्धुं शक्तं नास्ति। राष्ट्रियसभायाः अन्तर्गतायाः प्रत्यायोजित व्यवस्थापन सर्वकारीय आश्वासन समितेः ह्य उपवेशे मन्त्री गुरुङ सिंहप्रासादवर्तिनः पुरातन संसद भवनस्य पुनर्निर्माण कार्यं स्रोतसः सुनिश्चयनस्य कारणेन विलम्बायमानं वर्तते इति अज्ञापयत्। नगरीय मन्त्री गुरुङ भवनस्य पुनर्निर्माण कार्याय 60 कोटयः रूप्यकाणि अनुमितानि सन्त्यपि वित्तस्य प्राप्तेः अभावेन भवन निर्माणस्य अनुबन्धन प्रक्रिया अग्रे वर्धितुं शक्ता नास्तीति सूचितवती। रूसदेशीय सेनायां कार्यरतः अतिरिक्तः एको नेपाली नागरिकः मृतो वर्तते। रूसदेशीय सेनायां कार्यरतः कुन्दन सिंह नागलः मृत इति परराष्ट्र मन्त्रालयेन पूर्वेद्युः प्रकाशितायां विज्ञप्तौ ज्ञापितं वर्तते। विज्ञप्तौ मन्त्रालयेन नेपालस्य कृते रूसदेशस्य राजदूतस्य माध्यमेन रूसदेशीय सेनायां नियुक्तिं प्राप्य दिवंगतानां नेपाली नागरिकाणां शवान् यथाशीघ्रं नेपालं प्रेषयितुं आहतेभ्यः पीडित परिवारेभ्यश्च क्षतिपूर्तिं प्रदातुं च पुनः अनुरुद्धमस्तीति उल्लिखितं वर्तते। मन्त्रालयेन नेपाली नागरिकान् रूसदेशीय सेनायां न नियोक्तुं तत्र नियुक्तान् नेपालिनः तत्कालं नेपालं प्रत्यावर्तयितुं च रूसदेशीय राजदूतस्य माध्यमेन रूस सर्वकारः पुनः अनुरुद्धो वर्तते। एवमेव यूक्रेन देशे बन्दीकृतान् 4 नेपालिनः शीघ्रं उन्मोच्य नेपालं प्रत्यावर्तयितुं यूक्रेन सर्वकारः कूटनीतिक माध्यमेन अनुरुद्धोऽस्तीति परराष्ट्र मन्त्रालयो ज्ञापयति। सर्वकारेण भारतीय दृष्ट्या कोरोना विषाणोः नूतन प्रजात्या भीता न भवितुं सर्वे अनुरुद्धा वर्तन्ते। स्वास्थ्य जनसंख्या मन्त्रालयस्य प्रवक्ता डाक्टर प्रकाश बुढाथोकी भारतस्य केरला राज्ये प्राप्तं संक्रमणं श्वास प्रश्वास सम्बद्धमस्तीत्यतः भयस्य अवस्था नास्तीति समस्पष्टयत्। संचार सूचना प्रविधि मन्त्री रेखा शर्मा कथयति नेपाले सामाजिक सञ्जालस्य प्रयोगः नैपालक सामाजिक मूल्य मान्यतानाम् अभ्यन्तरे संस्थाय विधातव्यः। सामाजिक सञ्जाल सम्बद्ध विधेय निर्माणस्य सम्बन्धे ह्यो मन्त्रालये सम्बद्ध पक्षैस्सह विहिते विमर्शने मन्त्री शर्मा नेपाली समाजः पाश्चात्य समाजात् पृथक् अस्तीति हेतुः अन्येषु देशेषु इव नेपालेऽपि सामाजिक सञ्जालः प्रयोक्तव्यः इति धारणा यथार्था नास्तीति समस्पष्टयत्। नेकपा एकीकृत समाजवादी दलस्य अध्यक्षः माधव कुमार नेपालः भाषते वर्तमान सर्वकारस्य विकल्पस्य अन्वेषणस्य आवश्यकता नास्ति। भरतपुर विमानस्थले ह्यः पत्रकारैस्सह अध्यक्षो नेपालः राष्ट्रियसभायाः आसन्न निर्वाचनेऽपि वर्तमान गठबन्धने सहकार्यं समन्वयश्च भविष्यतीति असूचयत्। नेकपा एमाले दलेन आयोजित झुलाघाट स्थानात् चिवा भन्ज्याङ स्थान पार्यन्तिका समृद्धये संकल्प यात्रा सफला सम्भूतेति निष्कर्षः प्रकाशितो वर्तते। इति समाचारः।